नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। उन्मादकवस्तु गूढसङ्घान् निर्मार्जयितुं निगृहीतुं केरल एक्सैस् सङ्घः सदा सन्नद्धः सुसज्जश्च भवतीति एक्सैस् मन्त्री श्री एम.बी. राजेश प्रस्तावितवान्। राज्ये उन्मादकवस्तूनाम् उपभोगाः उपयोगाश्च क्रमातीताः वर्धन्ते इति आक्षेपस्य पश्चात्तले एव मन्त्रिणः प्रख्यापनमिति श्रद्धेयं भवति। अतीत 5 दिनस्य आभ्यन्तरे 81.13 लक्षरूप्यकाणाम् उन्मादकवस्तून् निगृह्य 368 आगस्कारान् अगृहीत्। 60-300 व्यवहाराः पञ्जीकृताश्च। ऑपरेशन क्लीन स्टेट इति मुद्रावाक्यं स्वीकृत्य केरलराज्यात् उन्मादकवस्तुगूढसङ्घानां निष्कासनमेव पद्धत्याः लक्ष्यमिति श्री एम.बी. राजेश महोदयः प्रास्तौत् च। कांग्रेस हाईकमांड उन्नताधिकार समिति केरला प्रतिनिधिः दीवादास मुनुषी अनन्तपुरी देशे आगत्य UDF नेतृत्वयोगे सम्बन्धितवती। UDF योगे कांग्रेस प्रस्थानस्य अन्तःशैथिल्यम् अत्यन्तं गौरवतरमिति इतर घटककक्षिनेतारः अभिप्रायम् अकुर्वन् च। केरला कांग्रेस माणि विभागस्य UDF सङ्घेषु आगमनं च चर्चाविषये आगतम्। धन्यवादः।